शिवाष्टकम् प्रभुं प्राणनाथं विभुं विश्वनाथं जगन्नाथनादं सदानन्दबाजं भवद्भव्यभूतेश्वरं भूतनादं शिवं शङ्करं शिम्भुमेशानमेढे गलेरुण्डमालम् तनौ सर्पजालं महाकालकालं गणेशादिपालं जटाजूटगङ्गोत्तरङ्गैर्विशालं शिवं शङ्करं शिम्भुमेशानमे मुदा माकरं मण्डनं मण्डयन्तं महामण्डलं भस्मभूषाधरन्तम् अनादिं व्यापारं महामोहमारं शिवं शङ्करं शिम्भुमेशानमेडे सें पटादोनिवासं महाट्टहासं महापापनासं सदा सुप्रकाशं गिरीशं गणेशं सुरेशं महेशं शिवं शङ्करम् शिम्भुमेश्यानमीडे गिरीन्द्रात्मजा सगृहीतार्धदेहं गिरौ संस्थितं सर्वदा पन्नगेयं परब्रह्मब्रह्मादिभिर्वन्द्यमानं शिवं शङ्करं शिम्भुमेश्यानमीडे कपालं त्रिशूलं कराभ्यां ददानं पदाम्बोजनं रायकामं ददानं बलिवर्धयानं सुराणं प्रधानं शिवं शङ्करं शम्भुमेशानमीडे चरच्चन्द्रगात्रं गणानन्दपात्रं त्रिनेत्रं पवित्रं दने मित्रम् अपर्णा कलत्रं सदा सच्चरित्रं शिवं शङ्करं शम्भुमेशानमीडे हरं सत्पहारं चिताभूविहारं भवं वेदसारं सदा निर्विकारं श्मशाने वसन्तं मनोजं दहन्तं शिवं शङ्करं शिम्भुमेशानमीडे स्वयं यः प्रभाते नरसूलपाणे शूलपाणे पटिस्तोत्ररत्नं त्रिह प्राप्य रत्नं सुपुत्रं सुधन्यं सुमित्रं कलत्रं विचित्रै समाराध्यमोक्षं प्रयाति